अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलम्। शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां। सायङ्काले पठे नित्यं प्रातःकाले विशेषतः। सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः। सर्वबाधा विनिर्मुक्त सर्वत्र विजयी भवेत्। सर्पदर्शन काले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्।